ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಇವತ್ತು ಆಮಲಕಿ ಏಕಾದಶಿ. ಈ ದಿನ ಯಾರು ಶ್ರೀಲಕ್ಷ್ಮಿ ಮಾತೆ ಹಾಗೂ ಶ್ರೀಹರಿದೇವರ ಪೂಜೆ ಮಾಡಿ ಉಪವಾಸ ಮಾಡಿ ಈ ಮಂತ್ರವನ್ನು ಕೇಳ್ತಾರೋ ಅವರಿಗೆ ಉತ್ತಮ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗ್ತವೆ. ಯಾರು ಪೂಜೆ ಮಾಡಿ ಉಪವಾಸ ಮಾಡದೆ ಈ ಮಂತ್ರವನ್ನು ಕೇಳ್ತಾರೋ ಅವರಿಗೂ ಅನೇಕ ಶುಭ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗ್ತವೆ. ಆಮಲಕಿ ಏಕಾದಶಿಯ ಈ ದಿನ ನಾವು ಪದ್ಮಪುರಾಣದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ ಶ್ರೀ ವಿಷ್ಣು ವಿಜಯ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ, ಸಂಜೆ ಹಾಗೂ ನಾಳೆ ಬೆಳಿಗ್ಗೆ ಕೇಳಿದ್ರೆ ಪೂರ್ವಜನ್ಮದಲ್ಲಿ ಅಂದರೆ ಹಿಂದಿನ ಜನ್ಮದಲ್ಲಿ ಮಾಡಿದ ಪಾಪ ನಾಶವಾಗ್ತದೆ, ಅಪಾರ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ, ಗೆಲುವು ದೊರೆಯುತ್ತದೆ, ಸುಖ ಸಂತೋಷ ಲಭಿಸ್ತದೆ, ಅದೃಷ್ಟ ಕೈ ಹಿಡಿತದೆ ಮತ್ತು ಈ ಸಂಸಾರದ ಎಲ್ಲಾ ಸುಖ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಈ ಮಂತ್ರದಲ್ಲಿ ಇನ್ನೊಂದು ವಿಷಯವನ್ನು ಹೇಳಿದ್ದಾರೆ. ಅದೇನಂದ್ರೆ, ಈ ಮಂತ್ರವನ್ನು ನಿತ್ಯ ಅಂದ್ರೆ ಪ್ರತಿದಿನ ಕೇಳಿದ್ರೆ ಸರ್ವಕಾಮಿತ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗ್ತವೆ ಅಂತ. ಉಪವಾಸ ಮಾಡಿದವರು ಉಪವಾಸ ಬಿಡುವ ಸಮಯ ನಾಳೆ ಬೆಳಿಗ್ಗೆ ಅಂದ್ರೆ ಮಾರ್ಚ್ 11ರ ಬೆಳಿಗ್ಗೆ 6:34ರಿಂದ 8:13ರ ಮಧ್ಯದ ಸಮಯ. ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ಈ ಏಕಾದಶಿಯ ಹೆಸರು ಆಮಲಕಿ ಏಕಾದಶಿ ಯಾಕೆ ಅಂತ ತಿಳ್ಕೊಳ್ವ. ಇದು 99% ಜನರಿಗೆ ಗೊತ್ತಿಲ್ಲ. ಆಮಲಕಿ ಅಂದ್ರೆ ನೆಲ್ಲಿಕಾಯಿ. ಈ ಏಕಾದಶಿಯಂದು ನೆಲ್ಲಿಕಾಯಿ ವೃಕ್ಷಕ್ಕೆ ಅಂದ್ರೆ ಮರಕ್ಕೆ ಪೂಜೆ ಮಾಡಬೇಕು ಮತ್ತು ಶ್ರೀಹರಿದೇವರಿಗೆ ಆಮಲಕಿಯನ್ನು ಅರ್ಪಿಸಬೇಕು. ಈ ಎರಡು ಕೆಲಸಗಳನ್ನು ಇವತ್ತು ಮಾಡಿದ್ರೆ ದೀರ್ಘಾಯುಷ್ಯ ಮತ್ತು ಆರೋಗ್ಯವಂತ ಜೀವನ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಯಾಕಂದ್ರೆ ಆಮಲಕಿ ಅಂದ್ರೆ ನೆಲ್ಲಿಕಾಯಿ ದೀರ್ಘಾಯುಷ್ಯದ ಪ್ರತೀಕ. ಹಾಗಾಗಿ ಇವತ್ತು ನಿಮ್ಗೆ ನೆಲ್ಲಿಕಾಯಿಯ ಮರ ಮತ್ತು ನೆಲ್ಲಿಕಾಯಿ ಸಿಕ್ಕಿದ್ರೆ ಈ ಎರಡು ಕೆಲಸವನ್ನು ತಪ್ಪದೇ ಮಾಡಿ. ಪ್ರಯತ್ನ ಪಟ್ಟರೂ ನಿಮ್ಗೆ ನೆಲ್ಲಿಕಾಯಿ ಮತ್ತು ನೆಲ್ಲಿಕಾಯಿಯ ವೃಕ್ಷ ಸಿಗದಿದ್ರೆ ಮನಸ್ಸಿನಲ್ಲೇ ಶ್ರೀಹರಿದೇವರಿಗೆ ನೆಲ್ಲಿಕಾಯಿಯನ್ನು ಅರ್ಪಿಸಿ ಮತ್ತು ಮೊಬೈಲಲ್ಲಿ ನೆಲ್ಲಿಕಾಯಿ ವೃಕ್ಷದ ಫೋಟೋ ಓಪನ್ ಮಾಡಿ ಅದಕ್ಕೆ ಅಗರಬತ್ತಿ ಹಾಗೂ ದೀಪ ಹಚ್ಚಿ ಆರತಿಯನ್ನು ಮಾಡಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಸೀತಾಮಾತೆಯ ತಂದೆಯ ರಾಜ್ಯದ ಹೆಸರೇನು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ, ವಿದೇಹ. ಹಾಗಾಗಿಯೇ ಸೀತಾಮಾತೆಯನ್ನು ವೈದೇಹಿ ಅಂತ ಕರೆಯುವುದು. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಇಮ್ಮಾರ್ಟಲ್ ಗೇಮಿಂಗ್. ಇಮ್ಮಾರ್ಟಲ್ ಗೇಮಿಂಗ್ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಆಮಲಕಿ ಏಕಾದಶಿ ಯಾವ ಮಾಸದಲ್ಲಿ ಬರುತ್ತದೆ? ಎ, ಶ್ರಾವಣ ಮಾಸದಲ್ಲಿ, ಬಿ, ಮಾರ್ಗಶೀರ್ಷ ಮಾಸದಲ್ಲಿ, ಸಿ, ಆಷಾಢ ಮಾಸದಲ್ಲಿ, ಡಿ, ಫಾಲ್ಗುಣ ಮಾಸದಲ್ಲಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ವಿಷ್ಣು ವಿಜಯ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ವಿಷ್ಣವೇ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನಮೋಸ್ತು ತೇ ಕ್ಷತ್ರ ವಿನಾಶಾಯ ರಾಮಾಯ ರಾಮಾಯ ದಶಾಸ್ಯ ನಾಶಿನೇ ಪ್ರಲಂಬಹಂತ್ರೇ ಶಿತಿವಾಸಸೇ ನಮೋ ನಮೋಸ್ತು ಬುದ್ಧಾಯ ಚ ದೈತ್ಯ ಮೋಹಿನೇ ಸರ್ವಕಾಮಪ್ರದಂ ನಿತ್ಯಂ ದೇವದೇವಸ್ಯ ಕೀರ್ತನಂ ಅತಃ ಪರಂ ಮಹಜ್ಞಾನಂ ನ ಭೂತಂ ನ ಭವಿಷ್ಯತಿ. ನಮೋಸ್ತು ತೇ ಕ್ಷತ್ರ ವಿನಾಶಾಯ ರಾಮಾಯ ರಾಮಾಯ ದಶಾಸ್ಯ ನಾಶಿನೇ ಪ್ರಲಂಬಹಂತ್ರೇ ಶಿತಿವಾಸಸೇ ನಮೋ ನಮೋಸ್ತು ಬುದ್ಧಾಯ ಚ ದೈತ್ಯ ಮೋಹಿನೇ ಸರ್ವಕಾಮಪ್ರದಂ ನಿತ್ಯಂ ದೇವದೇವಸ್ಯ ಕೀರ್ತನಂ ಅತಃ ಪರಂ ಮಹಜ್ಞಾನಂ ನ ಭೂತಂ ನ ಭವಿಷ್ಯತಿ. ನಮೋಸ್ತು ತೇ ಕ್ಷತ್ರ ವಿನಾಶಾಯ ರಾಮಾಯ ರಾಮಾಯ ದಶಾಸ್ಯ ನಾಶಿನೇ ಪ್ರಲಂಬಹಂತ್ರೇ ಶಿತಿವಾಸಸೇ ನಮೋ ನಮೋಸ್ತು ಬುದ್ಧಾಯ ಚ ದೈತ್ಯ ಮೋಹಿನೇ ಸರ್ವಕಾಮಪ್ರದಂ ನಿತ್ಯಂ ದೇವದೇವಸ್ಯ ಕೀರ್ತನಂ ಅತಃ ಪರಂ ಮಹಜ್ಞಾನಂ ನ ಭೂತಂ ನ ಭವಿಷ್ಯತಿ. ನಮೋಸ್ತು ತೇ ಕ್ಷತ್ರ ವಿನಾಶಾಯ ರಾಮಾಯ ರಾಮಾಯ ದಶಾಸ್ಯ ನಾಶಿನೇ. प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति। नमोऽस्तु ते क्षत्रविनाशाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महज्ज्ञानं न भूतं न भविष्यति।